रामाय रामाभ्यां नामेभ्यः रामात् रामाभ्यां नामेभ्यः रामस्य रामयोः रामाणां रामे रामयोः रामेषु हे रामौ हे रामाः एवं देव मुकुंद शिव हर प्रभृतयः इकारान्तः पुल्लिङ्गः हरिशब्दः हरिः हरि हरयः हरिं हरि हरीन् हर्ना हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरेगे हरिभ्यां हरिभ्यः हरेगे हर्योः हरीणां हरौ हर्योः हरिषु हे हरे हे हरि हे हरयः एवं रवि कवि मुनि विद्धि श्रीपति प्रभृतयः इकारान्तः पुल्लिङ्गः पति शब्दः पतिः पति पतयः पतिं पति पतीन् पत्यापतिभ्यां पतिभिः पत्ये पतिभ्यां पतिभ्यः पत्युः पतिभ्यां पतिभ्यः पत्युः पत्योः पतीनां पत्यौ पत्योः पतिषु हे पते हे पति हे पतयः इकारान्तः पुल्लिङ्गः सखी शब्दः सखा सखायौ सखायः सखायं सखायो सखीन् सख्या सखिभ्यां सखिभिः सख्ये सखिभ्यां सखिभ्यः सख्युः सखिभ्यां सखिभ्यः सख्युः सख्योः सखीलं सख्यौ सख्योः सखिषु हे सखे हे सखाय हे सखायः उकारान्तः पुल्लिङ्गः गुरुशब्दः गुरुः गुरुगुरवः गुरुं गुरु गुरून् गुरुना गुरुभ्यां गुरुभिः हे गुरुभ्यां गुरुभ्यः गुरोः गुरुभ्यां गुरुभ्यः गुरोः गुर्वोः गुरूणां गुरौ गुरुवोः गुरुषु हे गुरो हे गुरु हे गुरवः एवं शम्भु विष्णु भानु सूनु प्रभृतयः ऋकारान्तः पुल्लिङ्गः दातृशब्दः दाता दातारौ दातारः दातारं दातारौ दातॄन् दात्रा दातृभ्यां दातृभिः दात्रे दातृभ्यां दातृभ्यः दातुः दातृभ्यां दातृभ्यः दातुः दात्रोः दातॄणां दातरि दात्रोः दातृषु हे दाताः हे दातारौ हे दातारः एवं कर्तृ धातृ वक्तृ नक्तृ ऋकारान्तः पुल्लिङ्गः पितृशब्दः पिता पितरौ पितरः पितरं पितरौ पितॄन् पित्रा पितृभ्यां पितृभिः पित्रे पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पित्रोः पितॄणां पितरि पित्रोः पितृषु हे पिताः हे पितरौ हे पितरः एवं भ्रातृ जामातृ देवृ सव्यस् नृशब्दाः ऐकारान्तः पुल्लिङ्गः स्त्रीलिङ्गश्च रै शब्दः राः रायौ रायः रायं रायौ रायः रायाराभ्यां नाभिः रायेराभ्यां नाभ्यः रायराभ्यां नाभ्यः रायः रायोः रायं रायि रायोः रासु हे राः हे रायौ हे रायः ओकारान्तः पुल्लिङ्गः ओकारान्तः पुल्लिङ्गः स्त्रीलिङ्गश्च गो शब्दः गौः गावौ गावः गां गावो गाः गवा गोभ्यं गोभिः गवे गोभ्यं गोभ्यः गोः गोभ्यं गोभ्यः गोः गवोः गवं गवि गवोः गोषु हे गौः हे गावो हे गावः औकारान्तः पुल्लिङ्गः ग्लौ शब्दः ग्लौः ग्लावौ ग्लावः ग्लावं ग्लावौ ग्लावः ग्लावा ग्लोभ्यां ग्लोभिः ग्लावे ग्लोभ्यां ग्लोभ्यः ग्लावः ग्लोभ्यं ग्लोभ्यः ग्लावः ग्लावोः ग्लावं ग्लावि ग्लावोः ग्लासु हे ग्लौः हे ग्लावौ हे ग्लावः धन्यवादः धन्यवादः।